सर्गः कृतोद्वाहे गते तस्मिन् ब्रह्मदत्ते च राघव अपुत्रः पुत्रलाभाय पौत्रीमिष्टिमकल्पयत् इष्ट्यां तु वर्तमानायां कुशनाभं महीपतिम् उवाच परमोदारः कुशो ब्रह्मसुतस्तदा पुत्रस्ते सदृशः पुत्रा भविष्यति सुधार्मिकः गाधिं प्राप्स्यसि तेन त्वम् कीर्तिं लोके च शाश्वतीम् एवमुक्त्वा कुशो रामा कुशनाभं महीपतिम् जगामाकाशमाविश्य ब्रह्मलोकं सनातनम् कस्यचित्त्वथ कालस्य कुशनाभस्य धीमतः जज्ञे परमधर्मिष्ठो गाधिरित्येव नामतः सपिता मम काकुत्स्था गाधिः परमधार्मिकः कुशवंशप्रसूतोऽस्मि कौशिको रघुनन्दना पूर्वजा भगिनी चापि मम राघव सुव्रता नाम्ना सत्यवती नाम रुचिके प्रतिपादिता सशरीरागता स्वर्गम् भर्तारमनुवर्तिनी कौशिकी परमोदारा प्रवृत्ता च महानदी दिव्यान्योदका रम्या हिमवन्तमुपाश्रिता लोकस्य हितकामार्थम् प्रवृत्ता भगिनी मम ततोऽहं हिमवत्पार्श्वे
वसामि निरत सुखम्। भगिन्यां स्नेह संयुक्तः कौशिक्यां रघुनन्दना सा तु सत्यवती पुण्या सत्ये धर्मे प्रतिष्ठिता पतिव्रता महाभागा कौशिकी सरितां वरा। अहं हि नियमाद्रामा हित्वा तां समुपागतः सिद्धाश्रममनुप्राप्य सिद्धोऽस्मि तव तेजसा। एषा राममोत्पत्तिः स्वस्य वंशस्य कीर्तिता देशस्य च महाबाहो यन्मां त्वं परिपृच्छसि। गतोर्धरात्रः काकुत्स्था कथा कथयतो मम निद्रामभ्येहि भद्रन्ते मा भूद्विघ्नो ध्वनिहनः। निष्पन्दास्तरवः सर्वे निलीना मृगपक्षिणः नैशेन तमसा व्याप्ताः दिशश्च रघुनन्दना। शनैर्वियुज्यते सन्ध्या नभो नेत्रैरिवावृतम् नक्षत्रतारागहनम् ज्योतिर्भिरवभासते। उत्तिष्ठति च सीतांशुः शशीलोकतमोनुदः। हलादयन् प्राणिनां लोके मनांसि प्रभया विभो। नैशानि सर्वभूतानि प्रचरन्ति ततस्ततः यक्षराक्षससङ्घाश्च रौद्राश्च पिशिताशनाः। एवमुक्त्वा महातेजाः विरराम महामुनिः साधु साध्विति तं सर्वे मुनयो ह्यभ्यपूजयन्।
कुशिकानामयं वंशो महान् धर्मपरः सदा ब्रह्मोपमा महात्मानः कुशवंश्या नरोत्तमाः विशेषेण भवानीव विश्वामित्रो महायशाः कौशिकी सरितां श्रेष्ठा कुलोद्योतकरी तव इति तैर्मुनिशादूलैः प्रशस्तः कुशिकात्मजः निद्रामुपागमच्छ्रीमान् हस्तंगत इवांशुमान् रामोऽपि सह सौमित्रिः किञ्चिदागत विस्मयः प्रशस्य मुनिशार्दूलम् निद्रां समुपसेवते इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे चतुस्त्रिंशः सर्गः। अथ पञ्चत्रिंशत् सर्गः।